सप्ताधिकशततमः सर्गः। रामप्रतिवचनं। पुनरेव ब्रुवाणन्तं भरतं लक्ष्मणाग्रजः प्रत्युवाच ततः श्रीमान् ज्ञातिमध्ये विसत्कृतः उपपन्नमिदं वाक्यं यत्त्वमेव भाष्यताः जातः पुत्रो दशरथात् कैकेय्यां राजसत्तमात् पुरा भ्रातः पिता नः स मातरं से सुमध्वहं मातामहे समाश्रौषीद्राज्यशुल्कमनुत्तमं दैवासुरे च सङ्ग्रामे जनन्ये तव पार्थिवः सम्प्रहृष्टो ददौ राजा वरमाराधितुः प्रभो ततः सा सम्प्रतिश्राव्य तव माता यशस्विनी अयाचत नरश्रेष्ठं द्वौ वरवर्णिनी तव राज्यं नरव्याघ्र मम प्रव्राजनं तथा तौ च राजा तदा तस्यै नियुक्तः प्रददौ वरौ तेन पित्रा महप्यत्र नियुक्तः पुरुषर्षभा चतुर्दशवने वासं वर्षाणि वरदानिकं सोऽहं मनमिदं प्राप्तो निर्जनं लक्ष्मणान्वितः सीतया च प्रतिद्वन्द्वः सत्यवादे स्थितः पितुः भवानपि तथेत्येव पितरं सत्यवादिनं कर्तुर्मर्हति राजेन्द्र क्षिप्रमेवाभिषेचनात् ऋणान्मोचय राजानं मत्कृते भरतप्रभुं पितरं त्राहि धर्मज्ञं मातरं चाभिनन्दया श्रूयते हि पुरातात श्रुतिर्गीता यशस्विना गयेन यजमानेन गयेष्वेव पितॄन् प्रति पुन्नां नो नरकाद्यस्मात् पितरं त्रायते सुतः तस्मात् पुत्र इति प्रोक्तः पितॄन्यः पाति सर्वतः एष्टव्या बहवः पुत्रा गुणवन्तो बहुश्रुताः तेषां वै समवेतानाम् आपि कश्चिद् गयां व्रजेत् एवं राजर्षयः सर्वे प्रतीता राजनन्दना तस्मात् त्राहि नरश्रेष्ठ पितरं नरकात् प्रभो अयोध्यां गच्छ भरतं प्राकृतिरनुरञ्जया शत्रुघ्नसहितो वीरा सह सर्वैर्द्विजातिभिः प्रवेक्ष्य दण्डकारण्यामहमप्यविलम्बयन् आभ्यान्तु सहितो राजन् वैदेह्या लक्ष्मणेन च त्वं राजा भरत भव स्वयं नराणां मनान्यामहमपि राजराण्मृगाणां गच्छत्वं पुरवरमद्य सम्प्रहृष्टः संहृष्टस्त्वहमपि दण्डकान् प्रवेक्षे छायान्ते दिनकरभाः प्रबाधमानं वर्षत्रं भरतकरोत् मूर्ध्निशीताम् एतेषामहमपि काननाद्रुमाणां छायां ताम् अतिशयिनीं सुखी श्रयिष्ये शत्रुघ्नः कुशलमतिस्तु ते सहायः सौमित्रिर्मम विदितः प्रधानमित्रं चत्वारस्तनयवरा वयं नरेन्द्रं सत्यस्थं भरतचराममाविषीद इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रकायां संहितायाम् अयोध्याकाण्डे रामप्रतिवचनं नाम सप्ताधिकशततमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।